नमो नमः। इदम् आकाशवाण्याः देहलीकेन्द्रम् अस्ति। संस्कृतसौरभम् इति कार्यक्रमान्तर्गते श्रूयतां वार्तालापः। शीर्षकः अस्ति संस्कृतश्लोकेषु होलिकोप्रसङ्गः। मया सह अस्ति डॉक्टर मीनाक्षी मिश्रा। अहमस्मि डॉक्टर नवीनपाण्डेयः। नमो नमः महोदय। नमो नमः। अस्माकं कृते होलिका उत्सवस्य विषये किञ्चित् परिचयं ददातु। अस्तु, नमो नमः नवीन महोदयः। यथा वयं बाल्यकालात् शृण्वन्तः स्मः, एका कथा। सा कथा अस्माभिः अस्माकं पितृचरणैः श्राविता आसीत्। परञ्च अहं चिन्तयामि यत् अद्यतनीयाः ये बालाः सन्ति तेषां तथा श्रवणं न भवति। ते पाठ्यपुस्तकेषु अपि होलिकाविषयस्य कथाम् अपि प्रायः न शृण्वन्तः स्युः। अतः भवतः यथा प्रश्नः तथैव अहम् उत्तरं वदामि। एकदा आसीत् हिरण्यकश्यपु नामकः राजा। सः अतीव क्रूरः दुष्टः च आसीत्। तस्य पुत्रः प्रह्लादः अतीव भगवद्भक्तः। परञ्च सः दुष्टः हिरण्यकश्यपुः राजा पुत्रं प्रह्लादं भगवतः पूजां कर्तुं निरोधयति स्म। किन्तु सः पुत्रः प्रह्लादः न अङ्गीकरोति स्म। तदा हिरण्यकश्यपुना विभिन्नप्रकारकाः भयाः बाधाः स्वपुत्रस्य प्रह्लादस्य कृते उत्पादिताः। सः पुत्रं मारयितुं प्रयत्नरतः आसीत्। परञ्च प्रह्लादः सर्वदा वदति स्म, मम रक्षकः अस्ति मम ईश्वरः, मम भगवान् नारायणः हरि, भवान् मां मारयितुं न शक्नोति। एवं विविधप्रकारैः पर्वतैः सः बालः अधः पातितः, किन्तु तथापि भगवतः कृपया सः न मरितः। अनन्तरं गजस्य पादानाम् अधः सः क्षिप्तः, किन्तु गजसदृशाः अपि तं कोमलं बालकं मारयितुं न शक्तवन्तः। अनन्तरं हिरण्यकश्यपुना एका युक्तिः विचारिता। तस्य हिरण्यकश्यपुराज्ञः एका भगिनी आसीत्। तस्याः नाम आसीत् होलिका। सा भगवतः प्रसादेन एकां दुःशालां प्राप्तवती आसम्, उत्तरीयं प्राप्तवती आसीत्। अनन्तरं सा आशीर्वादमपि प्राप्तवती, वरं प्राप्तवती यत् अग्नौ अपि यदि सा तस्य आच्छादनरूपेण स्वीकारं करोति दुःशालस्य, तर्हि तस्याः प्रज्वलनं प्रघोर अग्नौ अपि भवितुं नार्हति। अतः सा हिरण्यकश्यपुना प्रार्थिता यत् भवती मम पुत्रं मारयतु। तदा सा होलिका पुत्रं प्रह्लादं स्व अङ्के स्वीकृत्य अग्नौ प्रविष्टवती। स्वस्य उपरि च भगवतः प्रसादेन प्राप्तम् उत्तरीयं स्थापितवती। सा चिन्तितवती यत् मम तु रक्षणं भगवता दत्तेन दुःशालेन भविष्यति, एषः बालकः तु प्रज्वलितः भविष्यति। किन्तु भगवता प्रतापेन तीव्रवायुः वहति, तद् उत्तरीयम् ऊढित्वा प्रह्लादस्य उपरि आगच्छति। स्वयमेव होलिका दग्धा भवति। प्रह्लादः भगवत्कृपया सुसुरक्षितः भवति। ततः आरभ्य एव अस्माकं भारतदेशे सर्वेपि जनाः तस्याः होलिकायाः नाम्ना एव प्रतिवर्षं तामेव होलिकाम् उद्दिश्य होलिकादहनं कुर्वन्तः सन्ति। तत्र श्लोकम् अस्ति किमपि होलिकायाः विषये? आम्, निश्चयेन। अत्र होलिकाविषये श्लोकाः उक्ताः सन्ति अस्माकं साहित्ये। सूर्य संवेदना पुष्ये दीप्ति कारुण्यगन्धने लब्धा शुभं होलिका पर्वेस्मिन् कुर्यात् सर्वस्य मङ्गलम्। कुर्यात् सर्वस्य मङ्गलम् अर्थात् पुष्पे सूर्यस्य संवेदनाया अस्ति, दीप्तिः कारुण्ययुक्ता अस्ति, सर्वेषां करुणाकारिणी अस्ति, सुगन्धेन च युक्ता अस्ति। लब्धा शुभं होलिका पर्वे, होलिकायां यदा वयं विभिन्न पदार्थानां प्रज्वालनं कुर्मः, गोमयपिण्डानां यदा प्रज्वालनं कुर्मः, तेन
प्रज्वालनेन वायुः प्रशुद्धः भवति। यद् वातावरणं सुमङ्गलम् अस्ति तद् वातावरणं सर्वेषां प्राणिनां मङ्गलं कुर्यात् इति भावः। इतोपि महोदय, बालानां कृते किमपि श्लोकम् अस्ति तत्र होलिका विषये? बालाः स्वजीवनपथे निरन्तरं वर्धमानाः भवन्तु, तदर्थं श्लोकः वर्तते। आयुर्धनं शुभ्रयशोवितानं निरामयं जीवन संविधानं समागतो होलिकोत्सवोऽयं ददातु ते माङ्गलिकं विधानं, ददातु ते माङ्गलिकं विधानम्। अस्य आशयः किमस्ति महोदय? अस्य आशयः अस्ति, अयं यः होलिका पर्व आगतः अस्ति, अयं होलिका पर्वः ते अर्थात् तुभ्यं तव कृते आयुं दद्यात्, भवान् आयुष्मान् भवतु, धनं दद्यात्, भवान् धनयुक्तः भवतु, शुभ्र यशोवितानं तव भवतु इत्युक्ते भवतः सुयशसः प्रसारः भवतु, निरामयं जीवन संविधानं भवतु, भवतः जीवनं सर्वदा निरामयं भवतु, समागतो होलिकोत्सवोऽयम्, अयं होलिका उत्सवः प्रायः एतदर्थम् एतत् सर्वं दातुमेव आगतः वर्तते इति आशयः। अस्तु महोदय, अस्य सैद्धान्तिक पक्षस्य विषये किमपि वदतु। निश्चयेन अस्माकं शास्त्रेषु उक्तमस्ति यत् फाल्गुनोत्सवः, होलिकोत्सवः फाल्गुन् मासस्य पूर्णिमायां जनैः आचर्यते। ऋतुश्च वसन्त ऋतुः भवति। पुनः वसन्त ऋतुः आह्लादकारकं भवति सर्वेषां। तादृशे आह्लादकारके वातावरणे अयं होलिकोत्सवः आगच्छति। फाल्गुन पौर्णमासी होलिका इति अस्माकं शास्त्रीयः सिद्धान्तः। तर्हि होलिकायाः लक्षणम् इति निर्णयसिन्धौ ग्रन्थे दत्तमस्ति। वयं पश्यामः, लोकाचारः अस्ति यत् फाल्गुनमासस्य पूर्णिमा यदा आगच्छति तदा रात्रिकाले होलिका दहनं भवति। दिवसे किमर्थं न भवति? वयं दिवसे अपि तु होलिका दहनं कर्तुं शक्नुमः, किन्तु वयं भारतीयाः, अस्माकम् आधारः, अस्माकं संस्कृतेः आधारः शास्त्राणि। अतः शास्त्रीयं वचनमस्ति यत् सा होलिका साह्यानव्यापिनी ग्राह्या। अतः वयं सायंकाले रात्रिकाले होलिका दहनं कुर्मः। तथैव ज्योतिर्निबन्धे अपि उक्तमस्ति, तदेव वचनम्, एतत् सायंकाले एव करणीयं होलिका दहनं। तदर्थं ज्योतिर्निबन्धे उक्तमस्ति, प्रतिपत् भूतभद्रासु या चार्चिता होलिका दिवा संवत्सरं च तद्राष्ट्रं पुरं दहति सादृतम्। अस्य अर्थः अस्ति यत् पूर्णिमायाः अनन्तरं यत् दिनं भवति तद् भवति प्रतिपद। यदि वयं पूर्णिमायां होलिका दहनं न कुर्मः, अपि तु प्रतिपदौ होलिका दहनं कुर्मः, अथवा तदा यदि भद्रा भवेत् तदा यदि होलिकायाः पूजां कुर्मः, होलिका दहनं कुर्मः, तर्हि तादृश पूजिता होलिका सम्पूर्ण आगामी होलिका पर्यन्तम्, इत्युक्ते पूर्ण संवत्सरं यावत् गच्छति तावत् पर्यन्तं पुरं, नगरं, राष्ट्रं सर्वमपि दहति, अर्थात् अतीव अनिष्टकारिका भवति। अर्थात् प्रतिपदा, चतुर्दशी, भद्रा अथवा दिवसे या होलिका पूजिता भवति सा वर्षपर्यन्तं तद् राष्ट्रं, तद् नगरं शीघ्रमेव भस्मीसात् करोति। अस्य किमपि श्लोकाः सन्ति अन्यत्र? अयं होलिका महोत्सवः भवत्कृते भवत्परिवारकृते च क्षैमस्थैर्यायुरारोग्यैश्वर्याभिवृद्धिकारकः भवतु इति अयं श्लोकः तु प्रायः होलिका पर्वणः शुभकामनाः दातुं केनचित् कविना विरचितः अस्ति। अस्य आशयः वर्तते यत् अयं होलिका महोत्सवः भवतः कृते, भवतः परिवारस्य च कृते क्षेम अर्थात् कल्याणकारकः भवतु, आयुस्थैर्यम् अर्थात् दीर्घ आयुयुक्तः भवतु, युवा शक्तिः प्राप्ता भवतु, ऐश्वर्यस्य अभिवृद्धिकारकः च भवतु इति अस्य श्लोकस्य आशयः। समाजस्य कृते किमपि श्लोकः अस्ति तत्र? निश्चयेन अस्माकं साहित्यं तादृशं सुदृढं सुपोषकं वर्तते यत् प्रतिनिमित्तम् अस्माकं साहित्ये श्लोकाः विस्तरेण उपलब्धाः भवन्ति। श्री सद्गुरु कृपा प्रसादेन सकल दुःख निवृत्तिः आध्यात्मिक प्रगतिः श्री भगवत् प्राप्तिर्च भवतु। अर्थात् अस्य अर्थः अस्ति यत् अयं यः होलिका पर्वः अस्ति, अस्मिन् पर्वणि
श्री सद्गुरु कृपा प्रसादेन अस्माकं ये गुरवः सन्ति, अस्माकं ये अभीष्टाः अनुकरणीयाः जनाः सन्ति, ये ज्येष्ठाः सन्ति, तेषां प्रसन्नता कारणेन अस्माकं जीवने यावन्ति दुःखानि सन्ति तानि सर्वाणि अपि दुःखानि निर्गतानि भवन्तु, अस्मासु आध्यात्मिक प्रगतेः विकासः भवतु, श्री भगवतः प्राप्तिश्च भवतु इति। अस्तु महोदय, तत्र किमपि तस्मिन्नेव समये वसन्त ऋतु तस्य आगमनं भवति, तेषां कृते किमपि अस्ति श्लोकरूपेण किमपि? अस्तु अस्तु, तदपि श्रावयामि, श्रूयताम्। अस्तु। वर्णानां पर्व इदं सर्वेभ्यः हर्षोल्लासप्रदं भवेत् इति कामये होलिका पर्वणः हार्दिक्यः शुभाशयाः। हार्दिक्यः शुभाशयाः। अस्तु, अस्य आशयः किमस्ति महोदय? इदं यः पर्व अस्ति, होलिका पर्व, सर्वेषां जनानां कृते, सर्वेषामपि भारतवासीयानां कृते हर्षप्रदः उल्लासप्रदश्च भवतु इति यः शुभकामनाः ददाति तस्य कामना। होलिका पर्वणः हार्दिक्यः शुभकामनाः अहं भवतः कृते ददामि इति श्लोके कविः वदति। इतोपि अग्रे किमपि श्लोकः अस्ति, यदि अस्माकं ये जनाः शृण्वन्तः तेषां कृते किमपि भवत्याः विचारः? मम विचारः इतोपि किञ्चित्, यत् वयं पश्यामः, अयं होलिकायां वयं वर्णैः एव किमर्थं क्रीणामः? वयं अन्यप्रकारेण अपि, यथा दीपोत्सवः भवति, तत्र वयं विस्फोटकैः स्वस्य उत्सवस्य आनन्दं स्वीकुर्मः, तर्हि अत्रापि तथा भवितुम् अर्हति। वर्णैः एव क्रीडनं किमर्थम्? अत्र एतद् वक्तुं शक्नुमः, अत्र वैज्ञानिकता वर्तते, यत् मनुष्याणां जीवनं वर्णमयम्। अस्माकम् इन्द्रधनुषः सप्तवर्णाः सन्ति, इन्द्रधनुषि सप्तवर्णाः। वयं प्रतिदैनिके जीवने विभिन्नवर्णानां प्रयोगं कुर्मः। वासराणाम् अनुसारम् अस्माकं वस्त्राणां वर्णाः भवन्ति, तर्हि अत्र वर्णमयम् अस्माकं जीवनं भवेत्, वयं दुःखिताः न स्याम, तदर्थम् अत्र वर्णैः क्रीडा क्रियते। अपि च चिकित्सा पद्धतिः अपि भवति वर्णैः। भवान् श्रुतवान् वा, यदि कश्चन वृद्धः भवति, तस्य जानुवेदना, स्कन्धवेदना इत्यादिकं भवति, तदा चिकित्सकः किं वदति, किं सूचयति, यत् तैलं स्थापयतु सूर्यस्य आतपे, तस्य उपरि एकं वर्णमयं, कदाचित् रक्तवर्णीयं, कदाचित् नीलवर्णीयं, कदाचित् पीतवर्णीयं कर्गदविशेषम् आगच्छति, सुनम्यं, प्लास्टिक् इत्युक्ते सुनम्यं, तत् कर्गदं स्थापनीयं, सुनम्यस्य स्थापनं करणीयम्। अनन्तरम् उपरि यः वर्णः भवति, तस्य वर्णस्य प्रभावः तस्मिन् तैले आगच्छति, तैलम् आकृषति वर्णस्य प्रभावम्। अनन्तरं यदा स्वस्य शरीरे तस्य प्रयोगः करोति, तर्हि तैलस्य वर्णस्य च संयुक्तः प्रभावः रोगं दूरीकर्तुं समर्थः भवति। अतः वर्णाः अस्माकं जीवने मनसः उपरि महत् प्रभावं जनयन्ति। अतः यदा वर्णैः क्रीडा भवति, वयं स्वस्य दुःखं, शोकं सर्वमपि विस्मरामः, जीवने एका नूतना स्फूर्तिः, प्रसन्नता स्वयमेव आगच्छति। अतः वर्णैः क्रीडनं मानसिकरोगाणां निराकरणार्थं वर्तते। अस्तु, इदानीं भवन्तः श्रुतवन्तः कार्यक्रमः संस्कृतसौरभकार्यक्रमान्तर्गतं संस्कृतश्लोकेषु होलिकाप्रसङ्गः। डॉक्टर नवीन पाण्डेयेन सह डॉक्टर मीनाक्षी मिश्र महोदयायाः वार्तालापः एतेन सह सम्पूर्णतां याति। नमो नमः।